अथ 46 सर्गः। गतेषु वानरेन्द्रेषु रामः सुग्रीवमब्रवीत् कथम् भवान् विजानीते सर्वम् वैमण्डलम् भुवः। सुग्रीवश्च ततो राममुवाच प्रणतात्मवान् श्रूयताम् सर्वमाख्यास्ये विस्तरेण वचो मम। यदा तु दुन्दुभिम् नाम दानवम् महिषाकृतिम् प्रतिकालयते वाली मलयम् प्रति पर्वतम् तदा विवेश महिषो मलयस्य गुहाम् प्रति। विवेश वाली तत्रापि मलयम् तज्जिघांसया। ततोऽहम् तत्र निक्षिप्तो गुहाद्वारि विनीतवत् न च निष्क्रामते वाली तदा संवत्सरे गते। ततः क्षतज वेगेन आपुपूरे तदाबिलम् तदहम् विस्मितो दृष्ट्वा भ्रातुः शोकविशार्दितः। अथाहम् गतबुद्धिस्तु सुव्यक्तम् निहतो गुरुः शिलापर्वतसङ्काशा बिलद्वारि मया कृता। अशक्नुवन्निष्क्रमितुम् महिषो विनशिष्यति। ततोऽहमागाम् किष्किन्धाम् निराशस्तस्य जीविते। राज्यम् च सुमहत्प्राप्य ताराम् चरुमया सह मित्रैश्च सहितस्तत्र वसामि विगतज्वरः। आजगाम ततो वाली हत्वा तम् वानरर्षभः। ततोऽहमददाम् राज्यम् गौरवाद्भययन्त्रितः। समाम् जिघांसुर्दुष्टात्मा वाली प्रव्यथितेन्द्रियः। परिकालयते वाली धावन्तम् सचिवैः सह। ततोऽहम् वालिना तेन सोऽनुबद्धः प्रधावितः। नदीश्च विविधाः पश्यन् वनानि नगराणि च आदर्शतलसङ्काशा ततो वै पृथिवी मया। अलातचक्रप्रतिमा दृष्टा गोष्पदवत्कृता। पूर्वाम् दिशम् ततो गत्वा पश्यामि विविधान् द्रुमान् पर्वतान् सदरीन् रम्यान् सरांसि विविधानि च। उदयम् तत्र पश्यामि पर्वतम् धातुमण्डितम् क्षीरोदम् सागरम् चैव नित्यमप्सरसालयम्। परिकाल्यमानस्तदा वालिनाभिद्रुतो ह्यहम् पुनरावृत्य सहसा प्रस्थितोऽहम् तदा विभो। दिशस्तस्यास्ततो भूयः प्रस्थितो दक्षिणाम् दिशम् विन्ध्यपादपसङ्कीर्णाम् चन्दनद्रुमशोभिताम् द्रुमशैलान्तरे पश्यन् भूयो दक्षिणतोपराम्। अपराम् च दिशम् प्राप्तो वालिना समभिद्रुतः। स पश्यन् विविधान् देशानस्तम् च गिरिसत्तमम् प्राप्य चास्तम् गिरिश्रेष्ठमुत्तरम् सम्प्रधावितः। हिमवन्तम् च मेरुम् च समुद्रम् च तथोत्तरम्। यदा न विन्दे शरणम् वालिना समभिद्रुतः ततो माम् बुद्धिसम्पन्नो हनुमान् वाक्यमब्रवीत्। इदानीम् मे स्मृतम् राजन् यथा वाली हरीश्वरः। मतङ्गेन तदा शप्तो ह्यस्मिन्नाश्रममण्डले प्रविशेद्यदि वै वाली मूर्धास्य शतधा भवेत्। तत्र वासः सुखोऽस्माकम् निरुद्विग्नो भविष्यति। ततः पर्वतमासाद्य ऋष्यमूकम् नृपात्मजा न विवेश तदा वाली मतङ्गस्य भयात्तदा। एवम् मया तदा राजन् प्रत्यक्षमुपलक्षितम् पृथिवीमण्डलम् सर्वम् गृहामस्म्यागतस्ततः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 46 सर्गः।